उपमन्युः उपमन्युः धौम्यमहर्षेः शिष्यः तस्य विद्याभ्यासः समाप्तः चेदपि गुरुः तं गुरुकुलात् न प्रेषितवान् प्रत्युत गोपालनकार्ये तं नियोजितवान् उपमन्युः प्रतिदिनं गुरुकूलियाः धेनोः अरण्यं नीत्वा चारयित्वा प्रत्यागच्छति स्म कदाचित् गुरुः उपमन्युं पृष्टवान् आदिनं भवान् अरण्ये एव भवति खलु एवं तर्हि बुभुक्षानिवारणं कथं क्रियते इति धेनवः यदा तृणानि चरन्त्यः भवन्ति तदा अहं समीपस्थान् ग्रामान् गत्वा भिक्षायाचनेन आहारं सम्पाद्य तेन उदरं पूरयामि इति उक्तवान् उपमन्युः तथा कार्यमध्ये अन्यत्र गमनं न उचितम् इति सूचिता वां धौम्यः केषाञ्चित्दिनानां अनन्तरं सः पुनः पृष्टवान् वत्स इदानीं भूक्षानिवारणं कथं क्रियते इति धेनोह गुरुकुलं प्रापय्य अनन्तरकाले ग्रामान् गत्वा भिक्षायाचनं करोमि इति उक्तवान् उपमन्यः असमये भिक्षायाचनीना गृहस्थाः न पीडनीयः अन्यच्छ भिक्षया यत् प्राप्यते तत् आश्रमस्य एव भवति इति उक्तवान् धौम्यः पुनः कानिचन दिनानि अतीतानि एकदा धौम्यः पृष्टवान् इदानीं कथं भुक्षानि वार्यते भवता इति

क्षीरस्य पानस्य अनन्तरम् तर्णकानां मुखात् ये क्षीरबिन्दवः पतन्ति तान् पीत्वा भुक्षाम् निवारयामि इति एतत् अपि अयुक्तम् इति सूचितवान् धौम्यः अनन्तरदिने उपमन्युना प्रातः अरण्यं प्रतिनीताः गावः सायंकाले प्रत्यागताः किन्तु उपमन्युः न प्रत्यागतः धौम्यः शिष्यस्य अन्वेषणम् कुर्वन् कैश्चित् शिष्यैः सह अरण्यम् कस्मिंश्चित् प्रपाते पतितः उपमन्युः तैः दृष्टः वेदनया मन्दम् क्रन्दनम् आसीत् तम् उपरि आनीय पृष्टवान् कथम् अत्र पतितवान् भवान् इति बुभुक्षाम् असहमानः अहम्

उपमन्युः तु तत् अस्वीकुर्वन् भिक्षारूपेण यत् प्राप्यते तस्य सेवनार्थं गुरोः अनुज्ञा आवश्यकी इति उक्तवान् भवतः गुरुभक्तिः अनन्या अतः आवां न केवलं सामान्यदृष्ट्या अपि तु विशिष्टया अन्तर्दृष्ट्या अपि भवन्तम् अनुगृह्णन्तौ स्वः इति उक्त्वा विशेषवरदानेन अनुगृह्य अश्विनी देवते ततः अदृश्ये जाते प्राचीने काले गुरुः शिष्यहितार्थाय विविधाः परीक्षाः आयोजति स्म इत्येतस्य उत्तमस्य उदाहरणम् अस्ति उपमन्युः